श्रीमान वेंकटनाथार्यः कवितार्किकेशरी वेदांताचार्यवर्यो मे निधत्तां सदा हृदि। ह्यः वैयाकरण वर्णनम् आरब्धम्। इदानीं वैयाकरण विषये महान् विचारः कृतः अनेन कविना। नाम कृशाणु मुखेन किं दिड्डाणञ्ज द्वयसच् दिड्डाणञ्ज द्वयसच् मात्रष्टयष्टक्वं वरपः इति एकं सूत्रम्। अनन्तरं चुटु इति एकं सूत्रम्। एवं नसिनसोः स्मास्मिनौ इति एकं सूत्रम्। तिप्तश्चि सिप्तस्थ मिप्वस्मस् त आतां जङ् ताम् आतां त्वम् इड्वहि महिम् इति एकं सूत्रम्। एवं अणचिच इति एकं सूत्रम्। ष्टुनाष्टुः सश्चोटि अचोन्त्यादिटि लोपो व्योर्वलि वृद्धिरेचि एचिबं दादाग्वदाप् नाच्चलौ इति एतानि सूत्राणि पाणिनिना अष्टाध्याय्यां कृतानि। एतेषां सूत्राणां कतिचित् शब्दान् पठन्तः एवमेव शब्दं पठन्तः वैयाकरणाः कठोरान् नाम कर्णकठोरान् शब्दान् दिवसान् नयन्ति, कालं नयन्ति। अवगतं वा? एतत् सर्वं व्याकरणसूत्रं। प्रत्येकस्यापि सूत्रस्य व्याख्यानं कुर्मः चेत् एकमासं द्विमासं भवति। दिड्डाणञ्जुद्वय सद्रत्नच् मात्रच् तयष्टक्तं क्वरपः इति सूत्रम्। चुटु इत्यनेन चकारः इति संज्ञाविधायकं सूत्रम्। नसिकसोः स्मास्मिनौ इति एकं शब्दप्रकरणे वर्तते। एवं तिप्तश्चि इदं किम् इत्युक्ते तिप्तश्चि इति तु वयं वक्तुं शक्नुमः। किम् इत्युक्ते रामः इति शब्दः अस्ति। रामः तत्र सु औजस् अम् औट्सस् इत्यादि 21 प्रत्ययेन शब्दाः। एवं धातुः वर्तते भवति, भवतः, भवन्ति इति। तद् तिप्तश्चि सिप्तस्थ इति सूत्रेण तत्र विधीयते। एतानि एवं सूत्राणि अनचिच इत्यादि सूत्राणि वैयाकरणैः कठोरश्रवण अनर्घरूपेण सन्तः दिवसान् नयन्ति, कालं यापयन्ति। न केवलम् अनन्तरश्लोकं पठन्तु। जोन्तश्चोटिशेषोऽख्यसखिसजुषोरु विरामोऽवसानं चेचेति व्यर्थवाचः सदसि यदि सतां साब्धिकाश्चेद्बुधा स्युः स्वमे सतां सदसि सज्जनाः यत्र पंडिताः वर्तन्ते तेषां सदसि किं करोति? जोन्तः षष्चोटि शेषोऽख्यसखि ससजुषोरुः विरामोऽवसानं चेच इति व्यर्थवाचनं कुर्वन्ति, शब्दप्रयोजनं कुर्वन्ति सात्विकाः। ते बुधाः इति उच्यते, पंडिताः इति उच्यते। तर्हि कथं किं तैरेवापराधं किं तैरपराधं वा? नटविट गणिका नृत्य हस्तप्रदादि। नटविट गणिका नृत्य नाम ये नर्तनं करोति खलु नटाः, नाट्यकर्तारः, एवं विटाः जारस्त्रियः, गणिकास्त्रियः, वेश्यास्त्रियः। एवं तेषां नृत्यं हस्तविक्षेपादि प्रचारैः किमस्ति? धोती धोती धतीति तकिट तकिट तिक्ताः तिक्तत्तकारः किमस्ति? यदा नर्तन कुर्वत्यः स्त्रियः यदा धोती दधि इत्यादि कुर्वन्ति तद्वत् एवं शब्दप्रयोगं कुर्वन्ति। अनेन किं प्रयोजनम् इति पृच्छति। श्लोकार्थः अवगतो वा मैडम? मैडम हेलो सर, जनार्दन सर, जनार्दन स्वामी
पुनः हलो एकवारं वद पुनः एकवारं वद श्लोकार्थः किमित्युक्ते सतां सदसि पंडितानां सदसि चोन्तः इति एकं सूत्रं सश्चोटि इति एकं सूत्रं ससजुषोरुः इति एकं सूत्रं विरामो अवसानम् इति एकं सूत्रं चेच इति सूत्रम् एते शब्दाः व्याकरणशास्त्रे सूत्ररूपेण पाणिनिना पठिताः एतादृश व्यर्थवाचः शाब्दिकाः पंडिताः भवन्ति ते प्रसिद्ध नटाः नाट्यकर्तारः विटाः गणिकास्त्रियः एवं नृत्यम् हस्तविक्षेपादिकं दोधि नटानां नृत्यं विटानाम् हस्ता गणिकानां पादविक्षेप इति दोधि धीधि इति मृदङ्गादि शब्दैः तकिट तकिट दिक् हादिक् तत्तकारैः इति तद्वत् भवता व्याकरण शब्द प्रयोगः भवता क्रियमाणं वर्तते अतः कः वा व्याकरणं पठति इति उच्यते न केवलं तत् उपरि वदति सूत्रैः पश्यन्तु सूत्रैः पाणिनिकीर्तितैर्बहुतरैः निष्पाद्य शब्दावलीं वैकुण्ठस्तवमक्षमा रचयितुं मिथ्याश्रमाः शाब्दिकाः पक्वान्नं महताश्रमेण विविधापुपाग्र सुपान्वितं निन्दाग्निनुरुन्धे मितबलानाग्रातुमप्यक्षमान् स्वामी पाणिनि कीर्तितैः पाणिनिना यत् उक्तं कथितं सूत्रं श्रूयते वा मैडम श्रूयते वा श्रूयते पाणिनिना कीर्तितैः बहुतरैः सूत्रैः पाणिनिना 400 सूत्राणि रचितानि अष्टाध्यायी इति ग्रन्थेन सुप्तिं तद्दिदादि प्रत्यय विधायकं शब्दावलिं शब्दानाम् आवलिः सुप्तिकं च जयो वाक्यम् इति वदन्ति सुबन्धं रामः कृष्णः इति पदं तिङन्तं भवति एदति इत्यादि पदम् एवं राम वासुदेवः राघवः इत्यादि तद्धित शब्दाः पश्यन्तु पाणिनिकीर्तितैः बहुतरैः शब्दावली निष्पाद्य सूत्रैः किं विष्णोः वैकुण्ठस्य स्तव वैकुण्ठस्तवानो भगवतो विष्णोः स्तुतिं कर्तुम् अक्षमाः समर्थाः भवन्ति असमर्थाः वर्तन्ते कुतः इत्युक्ते प्रकृतिप्रत्यय संयोगेन शब्दज्ञानम् अस्ति चेदपि तदर्थः न ज्ञातुं शक्यते अवगतं वा वैकुण्ठ तथा अकरणे महापण्डितः चेदपि सर्वजन सामान्यतया भगवत् स्तोत्रं कर्तुम् असमर्थाः वर्तन्ते न श्रूयते स्वामी इदानीं श्रूयते वा आं स्वामिन् आम् अथवा मिथ्याश्रमो नाम व्यर्थ एव श्रम अभ्यासः शाब्दिकः शब्दशास्त्र वैयाकरणाः वर्तन्ति कथम् इत्युक्ते एकम् उदाहरणं स्पष्टं करोति विविधाः अपूपा अग्र्य सूपान्वितम् अनेकविध गोधूमादि पिष्ट निर्मितं भक्ष्यपदार्थं सर्वम् अन्वितं भगताश्रमेण पक्त्वा अल्पं बलम् एवं मंद अग्निदाटरो येषां तान् अग्रातुं भोक्तुम् अक्षमान् अनुरुन्धे स्वामी येषां तावत् भोजने कर्तुं सामर्थ्यं वर्तते भोजनं केचन भोक्तुं समर्थाः भवन्ति तेषां कृते न दीयते नाम एतावत् सर्वदा भोजने असमर्थाः इदानीन्तनकाले वदामश्चेत् सर्वे तत्र सुगर् पेशेंट बीपी इत्यादि रूपेण वर्तन्ते तेषां कृते महत् परिवेषण योग्यं
अन्नादिकं निर्माणं सम्यक् भवति वा? न भवति। अवगतं वा? एवं व्याकरणशास्त्रे कटुशब्दानां प्रयोगं कुर्वन्ति चेत् तत्र किं प्रयोजनं? किमपि प्रयोजनं नास्ति। यतः व्याकरणमतं न समीचीनम् इति ईशानो वदति। तदा विश्वाससमाधानं कथयति, मही आभरणेषु, मही नाम भूमिः, पृथिव्याः आभरणभूताः वर्तन्ते वैयाकरणाः। तेषाम् उपरि महात्मकलयितु दोषसकलं, तेषाम् उपरि दोषं न आरोपयेत् इति वदति। कुतः इत्युक्ते पश्यन्तु स्वामिन्, कृतदुरितनिराकरणं व्याकरणं चतुरधीर दीनानाः उदजनगणनावसरे कनिट्टिकायां वरं जयति। स्वामी पश्यन्तु, कृतदुरितं, दुरितं नाम पापं, पापानां निराकरणं वेदाङ्गत्वेन उक्तं। वेदस्य अङ्गं भवति व्याकरणशास्त्रं। पाणिनीयं शिक्षाग्राणन्तु वेदस्य मुखं व्याकरणं स्मृतम् इति भगवान् पतञ्जलिरपि किं करोति महाभाष्ये? रक्ष ऊह आगमलक्क सन्देहाः प्रयोजनम् इति व्याकरणशास्त्रस्य प्रयोजनं कथयति। रक्षार्थम् अध्येयं व्याकरणम्। एकः शब्दः सम्यक् ज्ञातः स्वर्गे लोके कामधुक् भवति इति व्याकरणशास्त्रं। चतुरधीरधीनाः, चतुरधीः, चतुराधीः यस्य सः चतुरधीयः, तैः अधीयानाः अभ्यस्यमानाः ये बुधजनपण्डितानां गणनावसरे कनिट्टिकायाम् अत्यन्तं स एव वर्तते। नाम एतावत् व्याकरणशास्त्रपण्डिताः भवन्ति, ते एव प्रथमं भवति। नाम अङ्गुलीभिः परिगणनावसरे प्रथमं वैयाकरणाः भवन्ति, अनन्तरं नैयायिकाः भवन्ति इति वदति। कृतदुरितनिराकरणं व्याकरणं चतुरधीरधीयानाः उदजनगणनावसरे कनिट्टिकायां परं जयति इति। अनन्तरश्लोकः पातञ्जले विष्णुपदापगायाः पातं जले चापि नये भगाहम् आचक्षते शुद्धजमा प्रसूते तराचक्षे क्षते रागमदोक्षजे च। पश्यन्तु, पातञ्जले नये, पातञ्जलं नाम पतञ्जलि नाम मुनेः अयं पातञ्जलम् इति तेन रचितम् इदं महाव्याकरणशास्त्रं। पाणिनीयं महाशास्त्रं पादसाधुत्वलक्षणम् इति शास्त्रं। तत् किं करोति? विष्णुपदापगायाः, विष्णुपदापगा नाम गङ्गानदी, गङ्गाजले स्नानमिव अदोक्षते विष्णु भक्तिं च आरभ्यते इति। शुद्धिं, शरीर शुद्धिः यथा गङ्गानद्यां स्नाने भवति, तद्वत् पातञ्जल निर्मितं यत् गङ्गाजल स्नानं विष्णोः अनुरागरूपकर सर्वं व्याकरणशास्त्रेणैव भवति। तादृश पवित्रतमम् इदं व्याकरणशास्त्रं वर्तते। अतः किमर्थम् अस्य शास्त्रस्य उपरि भवता दोषारोपः क्रियते इति वदति। अनन्तरश्लोकः अपि च नृणाम् अनभ्यस्तपणाभृतीश गिरां दुरापा बुधराजगोष्ठी अबुद्धचाप शुचिपद्धतीनां युद्धक्षेमेवोद्धतयोद्धृतार्थः। अनेन किम् उच्यते इत्युक्ते अनभ्यस्तपणाभृतीश गिराम्, अनभ्यस्तं नाम्ना न अधीतम्, अनधीतं पणाभृतां शीर्षस्य, पणाभृतां नाम सर्पाणाम् ईशः कः? आदिशेषः। आदिशेषस्य अवतारभूतः पतञ्जलि महर्षिः। तस्य गिरां पाणिं यैः पंडितजनानां बुधजनानां गोष्ठीसभा दुरापा दुष्प्रवेशः भवति। नाम ये व्याकरणशास्त्रं न अधीतवन्तः ते सभायां प्रवेष्टुं दुष्प्रवेशः भवन्ति। बुधराजगोष्ठी कुतः इत्युक्ते उदाहरणं वदति। अबुद्धाः चापश्रुतेः, चापश्रुतिः नाम धनुर्वेदः, धनुर्वेदस्य मार्गः न
युद्धक्षेमेवो धृतयो धृतार्थः अतः योधानां समूहः युद्धस्य समरस्य क्षमे भूमिः तदानीं भवति नाम एतावत् किं युद्धं कर्तुम् असमर्थाः न कोऽपि जानाति तेषां तावत् कथं प्रवेशः युद्ध विजयः कथं प्राप्तुं शक्यते प्रवेशो वा कथं भवितुमर्हति अतः तद्वत् तादृशस्थाने इदं व्याकरणशास्त्रं वर्तते अवगतं वा अवगतं स्वामिन् अवगतं स्वामि नाम व्याकरणशास्त्रं नाधीतं चेत् सभायां प्रवेष्टुं प्रयोजनं नास्ति प्रविष्टः चेत् तत्र अपमानं गच्छति प्राप्नोति यदा इत्युक्ते धनुर्वेदपद्धतिं धनुर्वेदरीतिं यः न जानाति तं युद्धस्य मध्ये युद्धे तं प्रथमं वयं प्रेषयामश्चेत् किमपि प्रयोजनं नास्ति तद्वत् इत्यर्थः खसूचि भवति अनन्तरं भवति नाङ्गीकृतव्याकरण औषधानां पाठमवाचि सुगाढमास्ते कस्मिंचिदुक्ते पदे कथञ्चित् स्वैरं वपुस्सिद्ध्यति वेपदे च स्वामी अनन्तरश्लोकः अङ्गीकृतं नाङ्गीकृतं नाम दृढाभ्यासेन न स्वीकृतं येन व्याकरणं नाम औषधं तर्हि वाचि अपाठमं वक्तृदोषः भवितुमर्हति सुगाढमास्ते दृढतरं भवति कस्मिंचिदुक्ते तु पदे कथञ्चित् प्रकृतिप्रत्यादि ज्ञानपूर्वकं सुप्तिगन्धरूपं यदि वर्तते स्वैरं वपुः सिद्ध्यति वेपते च स्वच्छन्दं यथा शरीरं वर्तते तद् वेपते च नाम व्याकरणज्ञानं नास्ति चेत् सुप्तिगन्धपदानां ज्ञानाभावात् प्रयोगकुशलता न भवति तेन तस्य शरीरेपि कम्पनं जायते इति अन्तिमम् इदं व्याकरणशास्त्रविषयम् उक्त्वा समापयामि अद्य कृषाणो सखे शतकोटि पाणिनिगदितादपि पाणिनिगदितमेव व्याकरणम् आद्रियन्ते सन्तः किम् ऐन्द्रं चान्द्रं कासकृष्णं कौमारं साकटायनं गाभिजलम् इत्यादि व्याकरणम् अष्टव्याकरणानि वर्तन्ते परन्तु पाणिनीयं व्याकरणमेव अष्टाध्यायी सूत्रमेव सदा कुतः स्वीकुर्वन्ति इत्युक्ते विश्वासु वदति पाणिनीयमेव व्याकरणं प्रयोगोपयोगं प्रविशत् अप्रतीतिकारणमिति प्रयोग सुलभ वैदिक लौकिक शब्दानां प्रकृतिप्रतियोजनरूपेण यद् वर्तते पाणिनीयं महाशास्त्रं तदा तत्र सर्वेपि प्रवेशार्हाः भवन्ति प्रवेशं कृतवन्तः इति वदति सूत्रं पाणिनिबद्धं कण्ठे कलयन् समुद्भवति सुदृढम् अर्णादीनां धर्मान् भूत्वा विधिवत् बुधः प्रयुङ्क्ते सौ नाम पाणिनिना यद् सूत्रं निर्मितं तादृशसूत्रं किं यज्ञोपवीतरूपं ग्रन्थं कण्ठे गले मुखे उपनयन विधिना उच्चारणरूपेण धारयन् सः सत्सम्यक् कथयति सत्सु शब्दं प्रयोगं कर्तुं समर्थो भवति अतः पाणिग्रहण विधिना स्वीकरोति अतः पंडितानां पंडित ब्राह्मणादि वर्णानां ब्रह्मचर्यादि आश्रमादि ग्रहणानां च विशेषः भवति तदा अवश्यम् इदं पाणिनीयं महाशास्त्रम् अवश्यम् अस्माभिः अध्येयम् इति विश्वावसुः कथयति इतः परं वैदिकवर्णनम् इति वर्तते तद् आगामी मध्ये पश्यामः वा आं स्वामिन् आं स्वामी धन्योऽस्मि स्वामी हनुमान् नवम व्याकरण पंडितः